अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी फ्रांस संयुक्त राज्य अमेरिका देशयोः सफल यात्रां सम्पाद्य स्वदेशं प्राप्तवान्। फ्रांस देशे AI इति शिखर सम्मेलने सहभागितां कृतवान्। तावत् संयुक्त राज्य अमेरिका देशे राष्ट्रपतिना ट्रम्प इत्यमुना समं समाचरितं महत्वपूर्णेषु सन्धिपत्रेषु हस्ताक्षरणम्। दिल्ली प्रशासनं संघटनमुद्दिश्य जायमानः विमर्शः। मुख्यमन्त्रिणः नाम निर्धारणं नैव सञ्जातम्। प्रधानमन्त्रिणः मोदी इत्येतस्य आगमनानन्तरं साम्प्रतं दिल्ली भाजपा इति दलस्य मन्त्रणा सम्भाव्यते। वाराणसी नगरे काशी तमिल संगमम् इत्येतस्य तृतीय संस्करणस्य उद्घाटनम् अद्य। शिक्षामन्त्री धर्मेन्द्र प्रधानः उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः उपस्थितौ भविष्यतः। केन्द्रीय माध्यमिक शिक्षा मण्डलस्य 10-12 कक्षयोः परीक्षाणाम् अद्य प्रभृति भवेत् प्रारम्भः। प्रायः 44 लक्षाधिक छात्राः उपस्थिताः भवेयुः परीक्षासु। अपि च अन्ते विदेशमन्त्री डॉक्टर एस जयशंकरः जर्मनी देशस्य रक्षामन्त्रिणं बोरिस पिस्टोरियस इत्यमुं मिलितवान्। द्विपक्षीय सहयोगम् अथ यूक्रेन देशस्य विकासप्रकरणे समाचरिता चर्चा। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी फ्रांस संयुक्त राज्य अमेरिका देशयोः महत्वपूर्णां सफलयात्रां सम्पाद्य स्वदेशं प्राप्तवान्। एतस्मिन् यात्रावधौ प्रधानमन्त्री नरेन्द्र मोदी फ्रांस देशस्य राष्ट्रपतिम् इमानुएल मैक्रोन् इत्यमुम् अथ संयुक्त राज्य अमेरिकीयं राष्ट्रपतिं डोनाल्ड ट्रम्प इत्यमुं सम्मिल्य विभिन्नेषु द्विपक्षीयेषु वैश्विकप्रकरणेषु च चर्चां कृतवान्। अत्रान्तरे सर्वादौ प्रधानमन्त्री नरेन्द्र मोदी फ्रांस देशे राष्ट्रपतिना इमानुएल मैक्रोन् इत्यमुना समम् आर्टिफिशियल इंटेलिजेंस एक्शन समिट इति शिखर सम्मेलने सह अध्यक्षतां कृतवान्। ततः परं नेतृद्वयेन व्यापार निवेश हिंद प्रशांत क्षेत्रे सहयोगमुद्दिश्य चर्चा कृता। तत्रैव संयुक्त राज्य अमेरिका देशस्य यात्रावधौ प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यमुना समं सम्मिल्य व्यापार रक्षोर्जा प्रौद्योगिकी सन्निभेषु महत्वपूर्णेषु विषयेषु विस्तृत चर्चां कृतवान्। व्हाइट हाउस इत्यत्र समाचरिते एतस्मिन् उपवेशने भारत संयुक्त राज्य अमेरिका इति देशयोः मध्ये रणनीतिक सहभागिताम् इतोपि सुदृढयितुं सहमतिः सञ्जाता। तावत् प्रधानमन्त्रिणः मोदी इत्येतस्य एषा यात्रा वैश्विक सहयोगस्य संवर्धनदिशि भारतस्य स्थितेः सुदृढीकरणदिशायां च अतीव महत्वपूर्णा संसिद्धा इति। दिल्ली प्रदेशे प्रशासनस्य संघटनम् उद्दिश्य मन्त्रणाक्रमः अनवरतं समाचर्यमाणः अस्ति। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य संयुक्त राज्य अमेरिका देशात् आगमनात् प्राक् गतदिने एव सायं भाजपा इति दलस्य संघटन महामन्त्री VL सन्तोषः प्रदेशाध्यक्षेण वीरेन्द्र सचदेवा इत्यनेन केन्द्रीय राज्यमन्त्रिणा हर्ष मल्होत्रा इत्यनेन निर्वाचन सह प्रभारिणा अतुल गर्ग इत्यनेन प्रदेश संघटन महामन्त्रिणा पवन राणा इत्यमुना समं मन्त्रणां कृतवान्। आकल्यते यत् अग्रिमं सप्ताहं यावत् नवप्रशासनस्य संघटनं भविष्यति। ध्येयमिदं यत् एतस्मिन् विषये भाजपा इति दलस्य राष्ट्रियाध्यक्षस्य JP नड्डायाः, गृहमन्त्रिणः अमितशाहस्य अथ अन्यनेतॄणाम् अनेकाः मन्त्रणाः पूर्वमेव समाचरिताः। तावत् प्रधानमन्त्रिणा समं चर्चायाः अनन्तरं प्रशासन संघटन प्रक्रियायै कार्याचरणं समारप्स्यते। रजौरी गार्डन इति स्थलस्य विधायकः अथ दलस्य राष्ट्रियः सचिवः मनजिन्दर सिंह सिरसा इत्येषः उक्तवान् यत् प्रधानमन्त्रिणः स्वदेशम् आगमनानन्तरं शीघ्रमेव पर्यवेक्षकाणां नियुक्तिः कारयिष्यते। ततः अनन्तरं भाजपा इति विधायकदलस्य मन्त्रणा आयोजयिष्यते। शपथग्रहण समारोहस्य अनन्तरं यथा शीघ्रमेव नवप्रशासनस्य संघटनं भविष्यति। लोकसभायाः अध्यक्षः ओम बिर्लाः ऐषमः आयकर विधेयकम् अधिकृत्य विचारार्थं 31 सदस्यात्मिक्याः प्रवर समितेः संघटनं कृतवान्। भाजपा इति दलस्य सांसदः वैजयन्त पाण्डा इत्येषः समितेः अध्यक्षः निर्धारितं गतः।
एतस्यां समित्यां भाजपा इति दलस्य 14, कांग्रेस इति दलस्य 6, समाजवादी पार्टी इति दलस्य 2, तृणमूल कांग्रेस, डीएमके, टीडीपी, जेडीयू, शिवसेना उद्धव, बालासाहेब ठाकरे, राष्ट्रवादी कांग्रेस पार्टी, शरदचंद्र पवार इत्येतस्य च एकैकं सदस्याः समावेशिताः सन्ति। एतदतिरिच्य अन्यानि लघु-लघु-दलानि अपि एतस्याः महत्त्वपूर्णसमितेः भागत्वेन सन्ति। अवधेयं यत् वित्तमन्त्रिपदासीना निर्मला सीतारमणः गुरुवासरे लोकसभायाम् ऐषमः आयकरविधेयकम् उपस्थापितवती आसीत्। अथ लोकसभायाः अध्यक्षाय निवेदितवती आसीत् यत् एतद् विधेयकं विचारार्थं प्रवरसमितिं प्रति प्रेषितं स्यात् इति। ध्येयं यत् एतद् विधेयकं गतशताब्द्याः आयकर अधिनियमस्य स्थानं ग्रहीष्यति। एतस्य उद्देश्यं भारतस्य आयकरप्रणाल्याः सरलीकरणम्, आधुनिकीकरणं च अस्ति। एतद् विधेयकं विधिपरां भाषामपि सरलां करिष्यति, येन करदातारः प्रावधानानि सारल्येन अवगच्छन्तु। अत्रावधेयं यत् विधेयकस्य अन्तर्गतं नवाः करनियमाः नैव प्रवर्तयिष्यन्ते। विदेशमन्त्री डॉक्टर एस जयशंकरः भारतस्य लोकतन्त्रदिशायाम् आशां प्रकटितवान्। असौ सविशेषं कथितवान् यत् भारतस्य लोकतन्त्रेण भद्रं प्रदर्शनं कृतम्। डॉक्टर जयशंकरः गतदिने जर्मनी देशे म्यूनिख इति सुरक्षा सम्मेलने संभाषते स्म। सम्मेलनस्य विषयः आसीत् एक और दिन मतदान करने के लिए जीना, लोकतांत्रिक लचीलापन को मजबूत करना इति। विशेषज्ञैः समं समाचरिते चर्चावधौ विदेशमन्त्री डॉक्टर एस जयशंकरः भारतस्य संसदीय निर्वाचनस्य अथ सद्य एव नवदिल्ल्यां समाचरितस्य निर्वाचनस्य अपि उल्लेखं कृतवान्। एतस्मिन् चर्चावधौ नॉर्वे देशस्य प्रधानमन्त्री, संयुक्तराज्य अमेरिकायाः एलिसा स्लॉटकिन् अथ वार्सा इत्येतस्य मेयर पदासीनः अपि उपस्थिताः अभवन्। धर्म संस्कृतेः सर्वाधिक प्राचीन नगरद्वयस्य वाराणसी तमिलनाडु इत्येतस्य समागमोत्सवः काशी तमिल संगमम् इत्याख्यः अद्य प्रभृति वाराणसी नगरे समारभते। काशी तमिल संगमम् इत्येतस्य कार्यक्रमस्य तृतीय संस्करणस्य उद्घाटन समारोहे अत्र केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः, उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अथ केन्द्रीय सूचना प्रसारण मंत्री एल मुरुगन उपस्थिताः भविष्यन्ति। ध्येयं यत् वाराणसी नगरे आयोज्यमाने एतस्मिन् 10 दिवसीय कार्यक्रमे तमिलनाडु राज्यस्य पृथक् पृथक् क्षेत्रैः सम्बद्धाः प्रायः 1200 प्रतिनिधयः सहभागितां समाचरिष्यन्ति। तावत् तमिलातिथीनां स्वागतार्थं वाराणसी नगरे भव्य सज्जता समाचरिता अस्ति। इमे प्रतिभागिनः काशीम् अतिरिच्य प्रयागराज अयोध्यानगरयोः अपि दर्शनं करिष्यन्ति। सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा मण्डलस्य 10-12 कक्षयोः परीक्षाः अद्य प्रभृति समारभन्ते। परीक्षाः प्रायः 10:30 वादनात् मध्याह्नं 1:30 वादनं यावत् आयोजिताः भवेयुः। 10 वादनानन्तरं विद्यार्थिनः परीक्षाकेन्द्रेषु प्रवेशानुमतिं नैव प्राप्स्यन्ति। अवधेयं यत् केन्द्रीय माध्यमिक शिक्षा मण्डलेन विद्यार्थिनां परीक्षापरम् उद्वेगं न्यूनीकर्तुं, परीक्षासज्जतायां सहायतां च आपादयितुं तेभ्यः मनोसामाजिकपरामर्शसेवाः अपि समारब्धाः सन्ति। एताः सेवाः अप्रैल मासस्य 4 दिनाङ्कं यावत् उपलब्धाः भविष्यन्ति। तावत् प्रवर्तमानवर्षे प्रायः 42 लक्षाधिक विद्यार्थिनः एतासु परीक्षासु पञ्जीकृताः सन्ति। साम्प्रतं महाकुंभ वार्ता। तीर्थराजे प्रयागे पुनरपि श्रद्धालुसागरः दृष्टिं गतः। एतदनु त्रिवेणीति संगमे आस्थायाः पुण्यावगाहनं कुर्वतां श्रद्धालूनां संख्या साम्प्रतं यावत् 20 कोटितः अपि अधिका सञ्जाता। एतद्धिवार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।